अथ द्वारस्तोत्र अष्टमोऽध्यायः हरिः को वन्दिशेषवृन्द्यो वृन्दारकम् चन्दना चिरौदारविनाशकम् इन्दिरा चञ्चलापाङ्गनिराजितम् मन्दरोद्धारिव्रतोद्भुजा भोगिरम् प्रीणयामो वासुदेवम् देवता मण्डलाखण्डमण्डलम् प्रीणयामो वासुदेवम् सृष्टिसंहारलीलाविलासातम् पुष्टशाद्गुण्य विग्रहोल्लासिनम् दुष्टनिश्चेच संहारकर्मोद्यतं हृष्टपुष्टानुशिष्टप्रदा संशयं प्रीणयामो वासुदेवम् देवता मण्डलाखण्डमण्डलम् प्रीणयाम उन्नत प्रार्थिता शेषसंसाधकम् श्रीपदम् भिन्नकरमाशय प्राणिप्रेरकं तन्न किं तन्नकिन्ने विद्वत्सु मीमांसितं प्रीणयामो मासुदेवम् देवता ण्डलम् वासुदेवम् विप्रमुख्यैः सदा वेदवादोन्मुखैः सुप्रदापैक्षिदेशेश्वरैश्चार्चितम् अप्रतरत्योरुसं विद्गुणं निर्मलम् सप्रकाशादरानन्दरूपं परम् प्रीणयामो वासुदेवं। देवरामण्डलाखण्डमण्डलम् प्रीणयामो वासुदेवम् अत्ययो यस्य केनापि न क्त्वापि प्रत्ययो यद्गुणे उत्तमानं परः सद्य सङ्कल्पये को वरेण्यो वशी मद्य नैः सदा वेदवादोदितः प्रीणयामो वासुदेवं देवता मण्डलाखण्डमण्डलम् प्रीणयामो पश्यतां दुःखसन्ताननिर्मूलनं दृश्यतां दृश्यता नित्यजे नश्यतां दुरगं पश्यतां स्वेच्छया सज्जने स्वागतम् प्रेणय णयामो वासुदेवम् अग्रजं यस्य सर्वजा विग्रहो यस्य सर्वै गुणा एव हि उग्राज्योऽपि यस्यात्मजाग्र्यात्मजः सग्रहीत सदा यः दैवतं प्रीणयाम सुदेवम् देवता मण्डलाखण्डमण्डनम् प्रीणयामो वासुदेवम् अचिरुतो यो गुणैर्नित्यमेव अखिलै प्रच्युतो शेष दोषैः सदा पूर्तितः उच्यते सर्वमे ब्रह्म रुद्रेन्द्रभोरवयि सदा प्रीणयामो वासुदेवम् देवता मण्डलाखण्डमण्डलम् प्रीणयामो वासुदेवम् धार्यते येन विश्वं सदा जधिकम् वार्यते शेषदुःखं निजध्यायिना पार्यते सर्वमन्यैर्नयत्पार्यते पार्यते च अखिलं सर्वभूतैः सदा प्रीणयामो वासुदेवम् मण्डला मंदा खण्डमण्डनम् प्रीणयाम पापानियत् संस्मृते संशयम् सर्वदा यान्ति भक्त्या विशुद्धात्मराम् सर्वगुर्वादिगे वाणसंस्थानदः कुर्वते कर्म यत् प्रीतये सज्जनाः प्रीणयामो ण्डलम् प्रीणयामा वासुदेवम् अक्षयं कर्म यस्मिन् परे स्वर्पितम् प्रक्षयं यान्ति दुःखानि यन्नामदः अक्षरा योजरः सर्वदेवामृतः कुक्षिगं यस्य विश्वं सदाराधिकम् प्रीणयामो वासुदेवं देवता मण्डलाखण्डमण्डलं प्रीणयामो वासुदेवं नन्दितीर्थोरुसन्नामिनो नन्दिनः सन्दधाना सदानन्ददेवे मतिं मन्दः सारुण नन्दिता शेषदेवादिवृन्दं सदा प्रीणयामो वासुदेवं देवता मण्डला मण्डलाखण्डमण्डलं प्रीणया इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचितद्वारदत्त्वात्रे अष्टमाध्यायः